श्री गणेश मानस पूजा। नानारत्नविचित्रकं रमणीकं सिंहासनं कल्पितं स्नानं जाह्नवीवारिणा गणपते पीताम्बरं गृह्यताम्। कण्ठे मौक्तिकमालिका श्रुतियुगे द्वे धारिते कुण्डले नानारत्नविराजितोरविविभा युक्तकिरीटशिरे भाले चर्चितकेशरं मृगमदा मोदाङ्कितं चन्दनं नानावृक्षसमुद्गतं सुकुसुमं मन्दारदूर्वाशमिः गुग्गुलोद्भवधूपकं विरचितं दीपं त्वदग्रे स्थितं भक्षं मोदकसंयुतं गणपते क्षीरोदनं गृह्यताम्। ताम्बूलं मनसा मया विरचितं जम्बूफलं दक्षिणां साष्टाङ्गं प्रणतोऽस्मि ते मम कृतां पूजागृहाणं प्रभो। मे कामः सततं तवार्चनविधौ बुद्धिस्तवालिङ्गने स्वेच्छा ते मुखदर्शने गणपते भक्तिस्तु पादाम्बुजे। माता गणेशस्य पिता गणेशो भ्राता गणेशस्य सखा गणेशः विद्या गणेशो द्रविणं गणेशः स्वामी गणेश शरणं गणेशः। इतो गणेशः परतो गणेशः यतो यतो यामि ततो गणेशः। गणेशदेवात् परं न किञ्चित् तस्मात् गणेशं शरणं प्रपद्ये तस्मात् गणेशं शरणं प्रपद्ये।